कालिदासस्य काव्येषु शब्दानां भावपूर्णं नृत्यम् अस्ति। यदि शब्दाः अर्थेन सह सम्पृक्ताः भवन्ति तर्हि एव रसनिष्पत्त्या ब्रह्मानन्द सहोदर आनन्दः प्राप्यते। कविवर कालिदासस्य ग्रन्थेषु मङ्गलाचरणे इष्टदेवस्य शिवस्य स्तुतिः दृश्यते। अत्र महाकाव्य रघुवंशे कविवर कुलगुरु कालिदासः शिवशक्ति स्वरूपयोः पार्वती परमेश्वरयोः प्रारंभे आह्वानं करोति। अपि च विशिष्टरीत्या काव्यस्य व्याख्याम् अपि करोति। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ। सूर्यवंशस्य महात्म्यम् असीमितम्। रघुवंशस्य रचयिता कविः विनीतभावेन स्वस्य स्वल्पवाण्याः प्रसारं स्वीकृत्य तेषां नृपाणां गुणान् श्रुत्वा रघुवंशस्य सद्विषयकाव्यं कर्तुं प्रेरितः इति कालिदासः कथयति। क्व सूर्य प्रभो वंशो क्व चाल्प विषयामतिः इतीर्षुर्दुस्तरं मोहाद् उडुपेनास्मि सागरम् मंदः कवियशः प्रार्थी गमिष्याम्युपहास्यताम् प्रांशुलभ्ये फले लोभाद् उद्बाहुरिव वामन। कविवर कालिदासः दिलीपराजस्य वर्णनं करोति। उत्तमोत्तमस्य राज्ञः चरित्रस्य गुणान् शृण्वन्तु। व्यूढो रसको वृषस्कन्धः शाल प्रांशुर महाभूयः आत्मकर्म क्षमं देहं छात्रो धर्म इवाश्रितः तम वेधा विदधे नूनं महाभूत समाधिना तथा हि सर्वे तस्यासन् परार्थैक फलागुणाः। राजा दिलीपः महायशस्वी अतिशय पराक्रम युक्तः सद्गुणानां सागरः चक्रवर्ती प्रजापालन तत्परः ऐश्वर्यपूर्णः च। तथापि भूपतेः एकं महत् दुःखं वर्तते। निःसन्ततित्वम् अनपत्यता वा। धर्मपालने जातस्य एतस्य अवरोधस्य अन्वेक्षणेच्छाया दिलीपः राज्यभारं सचिवेषु विक्षिप्य महिष्या सुदक्षिणया सह वसिष्ठ ऋषेः आश्रमं प्रति जगाम। संतानार्थाय विधये स्वभुजादवतारिता तेन धूर्जगतो गुर्वी सचिवेषु निचिक्षिपे अथाभ्यर्च्य विधातारं प्रयतौ पुत्र कामया तौ दंपती वसिष्ठस्य गुरोर्जग्मतुराश्रमम्। कुलगुरु वसिष्ठेन दिलीपस्य कुशलं पृष्टम्। राज्ञा गुरुं प्रति सम्मानः प्रकटितः। उपपन्नं ननु शिवं सप्तशृङ्गेषु यस्य मे दैवीनां मानुषिणां च प्रतिकर्ता त्वमापदाम्। त्वएवं चिन्तमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धः कथं न स्युः संपदो मे निरापदः। आत्मीय भावेन दिलीपेन स्ववेदना गुरोः पुरतः प्रकटिता। किन्तु बद्ध्वां तवैतस्याम दृष्टसदृश प्रजं न मामवति सद्दीपा रत्नसुरपि मेदिनी। तया हीनं विधातर्मं कथं पश्यन्य दूयसे सिक्तं स्वयमिव स्नेहाद् बन्ध्यम् आश्रम वृक्षकम्। तस्मान्मुच्ये यथा तात संविधातं तथा हस्ति इक्ष्वाकूणां दुरापेर्थे त्वदधीना हि सिद्धयः।
अपुत्रत्वेन अतिव्यथितस्य दिलीपस्य मनसि कुटुम्बस्य अपूर्णता ऐश्वर्यस्य निरर्थकता च वर्तते। पुत्र अभावेन राजा दिलीपः न केवलम् इक्ष्वाकुवंशलोपस्य चिन्तने व्यथितः, अपि तु प्रजानां प्रति स्वधर्मस्य निर्वाहस्य मार्गे अवरोधस्य कारणम् अनपत्यता इति चिन्तयित्वा अति उद्विग्नः जातः। राज्ञः आत्यन्तिकां चिन्तां श्रुत्वा ध्यानावस्थितचेतसा वसिष्ठेन कारणम् अवबोधितम्। राजन् शृणोतु, पुरा शक्रमुपस्थाय तवोर्विं प्रथियास्यतः आसीत् कल्पतरुच्छाया माश्रितासुरभिः पथि धर्मलोपभयाद्राज्यं ऋतुस्नाता मनुस्मरन् प्रदक्षिणा क्रियार्हायां तस्यां त्वं साधुनाचरः अतः प्रजेति त्वां सुरभिधेनुः शशाप। अवजानासि मां यस्माद् अतस्ते न भविष्यति मत्प्रसूतिम् अनाराध्य प्रजा। शापो न त्वया राजन् न च सार्थिना श्रुतः न दत्याकाश गंगायाः श्रोतशुद्धाम दिग्गजे। शापस्तु भयंकरः, किन्तु शापे एव उच्छापः निहितः। गुरुणा शाप निवारणाय मार्गः कारुण्यभावेन प्रकटितः। ईप्सितं तद्वज्जानान् वित्ति सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूज्य पूजा व्यतिक्रमः किन्तु हविषे दीर्घसत्रस्य साचेदानीं प्रचेतसः भुजङ्गपिहितद्वारं पातालमधितिष्ठति। तस्मिन्नेव क्षणे कपिलवर्णा नन्दिनी वनातागता। तां पुण्यदर्शनां दृष्ट्वा वसिष्ठः उवाच। राजन्, आत्मनः सिद्धिम् अदूरवर्तिनीं विगणय। गुरुणा वसिष्ठेन पुत्रप्राप्त्यर्थं नन्दिनी परिचर्या उपदिष्टा। सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुघा सा। राजन्, ध्यानेन शृणोतु, वन्यवृत्तिः इमां शश्वत् आत्मानुगमनेन गां विद्यामभ्यसनेनैव प्रसादयितुमर्हसि। प्रस्थितायां प्रतिष्ठेताः स्थितायां स्थितिमाचरेः निषण्यायां निषिद्धास्यां पीताम्बसी पिबेरपः इत्याप्रसादादशास्त्वं परिचर्या परो भव अविघ्नमस्तु ते स्थेयाः पितेव धुरिपुत्रीणाम्। राजा सुधर्मचारिण्या सुदक्षिणया सह व्रतधारणं कृतवान्। आस्वादबद्भिः कवलैः स्त्रीणानां कण्डूयनैर्दंशनिवारणैश्च अव्याहतैः स्वैर्गतैश्च तस्याः सम्राट् समाराधन तत्परोऽभूत्। सम्राट् समाराधन तत्परोऽभूत्। स्थितामुच्चरितः प्रयातां निषेदुषीमासनबन्धधीर जलाभिलाषी जलमाददानां छायेव तां भूपतिरन्वगच्छत्। छायेव तां भूपतिरन्वगच्छत्। संध्याकाले वनतः आगतायाः धेनोः विधिवत् अर्चनां कृत्वा राज्ञा सुदीक्षणया अपि स्वधर्मस्य पालनं कृतम्। प्रदक्षिणीकृत्य पयस्विनी तां
सुदक्षिणा साक्षत पात्रहस्ता प्रणम्य चानर्च विशालमस्याः शृंगान्तरं द्वारमिवार्थ सिद्धे शृंगान्तरं द्वारमिवार्थ सिद्धे। एकविंशति दिनानि पर्यन्तं दिलीपेन स्नेहेन श्रद्धया च छायेव तां नन्दिनीम् अन्वगच्छता सेवा निर्व्यूढा। किन्तु द्वाविंशतितमे दिने अद्भुतं सञ्जातम्। अन्ये द्युरात्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनु गंगा प्रपातांत विरूढ़ चष्पम गौरी गुरोर्गह्वरमाविवेश गौरी गुरोर्गह्वरमाविवेश राजस्पदर्शा मनसापि हिंसै इत्यदृशोभा प्रहितीक्षणेन अलक्षिताभ्युत्पतनो नृपेण प्रदह्य चकर्ष तदीयमाक्रन्दितमार्तसाधोर् गुहान बुद्ध प्रतिशब्द दीर्घम रश्मिष्विवादाय नगेन्द्र सक्तां निवर्तयामास निपश्य दृष्टिम्। नन्दिनी धेनुं रक्षितुं यदा नृपः मृगेन्दस्य वधाय तूणीरात् शरमुद्धर्तुम् ऐच्छत् तदा तस्य करः सक्ताङ्गुलिः सन् अवतस्थे। बाहुरथ विवृद्ध मन्यु अभ्यर्णमागस्कृतमस्पृशद्भिः राजा स्वतेजोभिरदय्यतान्तर भोगीव मंत्रौषधि रुद्धवीर्या भोगीव मंत्रौषधि रुद्धवीर्या। तदा मनुष्यवाण्या सिंहः उवाच अलं महिपाल तव श्रमेण प्रयुक्तमप्यस्त्रमितो वृथा स्यात् न पादपोन्मूलन शक्तिरंहः शिलोच्चये मूर्छति मारुतस्य अपि च कैलास गौरं वृषमारुरक्षोः पादार्पणानुग्रहपूतपृष्ठम् अवेहि मां किं करमष्टमूर्ते कुम्भोदरं नाम निकुम्भमित्रम्। देवादिदेवस्य शिवस्य किङ्करः इति प्रास्थाप्य समीपस्थित तस्य देवदारोः कृते जगदम्बिकायाः पार्वत्याः कीदृशः पुत्रवत् स्नेहः आसीत् तत् दर्शयितुं सिंहः मधुरां कथाम् अकथयत्। अमुं पुरः पश्यसि देवदारुं पुत्रीकृतोऽसौ वृषभध्वजेन यो हेमकुम्भस्तननिः श्रुतानां स्कन्दस्य मातुः प्रयसां व्रसज्ञः कण्डूयमानेन कटं कदाचित् अन्यद्वीपेनोन्मथिता त्वगस्य अथेन मद्रे स्तनया शुशोच सेनाल्यमाली ढविमासुरास्त्रैः। अपि च शृण्वन्तु तदा प्रभुत्येव वनद्वीपानां त्रासार्थमस्मिन् महद्रिकुक्षौ व्यापारितः शूलभृता विधाय सिंहत्वं मङ्कागतसत्त्ववृत्ति। सिंहेन देवदारु समीपे आगतवन्तः पशून् हत्वा स्वबुभुक्षा तृप्तिया करणीया इति शिवस्य आदेशः मत्वा स्वीकृतः। दिलीपेन गुरोः आदेशात् नन्दिनी परिचर्या रक्षा च स्वीकृता। उभौ तौ अनुचरौ किङ्करौ। किन्तु अत्र सिंहः कुटिलमत्या कुतर्केण नृपं भ्रामयित्वा धेनुरक्षणस्य व्रतं त्यक्तुं प्रेरितवान्। अद्य अहं धेनुं लब्ध्वा प्रसन्नोऽस्मि तस्यालमेषाक्षुदितस्य तृप्त्यै प्रदिष्टकाला परमेश्वरेण उपस्थिता शोणितपार्णा मे सुरद्विषश्चन्द्रमसि सुधेव सत्वं निर्वर्तस्व विहाय लज्जां गुरोर्भवान् दर्शित शिष्य भक्तिः शस्त्रेण रक्षं यदशक्य रक्षं
न तद्यशः शस्त्रभृतां क्षिणोति, न तद्यशः शस्त्रभृतां क्षिणोति। पुरुषाधिराज दिलीपः मृगाधिराज सिंहस्य वचनं श्रुत्वा स्वविषये अपमानं शिथिलीचकार। अपि च नम्रभावेन धेनुं त्यक्त्वा स्वदेहं स्वीकर्तुं सिंहाय निवेदनं कृतवान्। संरुग्ध चेष्टस्य मृगेन्द्र कामं हास्यं वचस्तद्यदहं विवक्षुः अंतर्गतं प्राणभृतां हि वेद सर्वं भवान् भावमतः विधास्ये। मान्यः सम्मे सावर जंगमानां सर्गस्थिति प्रत्यवहार हेतुः गुरोरपीदं धनमाहिताग्नेः नश्यत् पुरस्तात् अनुपेक्षणीयम्। तर्हि त्वं मदीयेन शरीर वृत्तिं देहेन निर्वर्तयितुं प्रसीद। दिनावसान उत्सुक बालवत्सां विसृज्यतां धेनुरियं महर्षेः, विसृज्यतां धेनुरियं महर्षेः। इत्थं भूतेश्वरस्य अनुचरः स सिंहः गिरेर्गुहानाम् अन्धकारस्य स्वदंष्ट्राकिरणैः खण्डनं कुर्वन् किञ्चित् विहस्य च नृपं भूयः बभाषे। एकातपत्रं जगतः प्रभुत्वं, नवं वयः कान्तमिदं वपुश्च, अल्पस्य हेतोर्बहुहातुमिच्छं, विचारमूढा प्रतिभासि मे त्वम्। अपि तु भूतानुकंपा तव चेदियं गौ एका भवे स्वस्ति मति त्वदन्ते। जीवन पुनः स्वस्तदुपप्लवेभ्यः प्रजाः प्रजानाथ पितेव पासि। सिंहः नृपं तस्य प्रजानां पालक इति संबोध्य कथयति, यदि भवान् एकायाः धेनोः रक्षणे असमर्थः तत्कारणात् भयभीतः चेत् शृणोतु। अथैकधेनोपराधचण्डात् गुरो कृशानु प्रतिमा द्विभेषे, शक्योऽस्य मन्युर्भवता विनेतुं गहकोटिशः स्पर्शयता घटोऽग्नि, गहकोटिशः स्पर्शयता घटोऽग्नि। तद्रक्ष कल्याण परंपराणां भोक्तारमूर्जस्वलमात्मदेहं, महितल स्पर्शन मात्र भिन्नं वृद्धं हि राज्यं पदमेन्द्रमाहुः, वृद्धं हि राज्यं पदमेन्द्रमाहुः। सिंहस्य वाणीं श्रुत्वा पर्वतैरपि प्रतिध्वनिकृतः। यथा तदैव अर्थं नृपम् उच्चैः क्षत्रियविषये बभाषे इव। आर्य संस्कृतेः अनुरूपं तर्कं दत्त्वा दिलीपः कारुण्यभावेन सिंहं विज्ञापितवान्। अहं क्षत्रियः खलु, क्षतात् किल त्रायते इति उदग्रः क्षत्रस्य शब्दो भुवनेषु रूढः। राज्येन किं तद्विपरीत वृत्तेः प्राणैरुपक्रोशामनिमतैर्वा। अपि च कथं नु शक्यो अनुनायो महर्षेः विश्राणनाच्चान्यपयस्विनीनाम् इमामनूनां सुरभैरवैः रुद्रौजसा तु प्रभृतं त्वयास्याम्। ध्येयं स्वदेहार्पण निष्क्रयेण न्याया मया मोचयितुं भवतः न पारणा साद्विहता तवैवं भवेत् अलुत्पश्च मुनेः क्रियार्थः, भवेत् अलुत्पश्च मुनेः क्रियार्थः। सिंहस्य देवदारुं प्रति रक्षाधर्मस्य पालनम् उचितम्। तद्वत् नृपस्य नन्दिनी रक्षार्थव्रतम् उचितम्। एतं समानुदाहरणं दत्त्वा तयोः मध्ये वार्तालापेन मैत्रीभावः स्थापितः। अतः स्वदेहस्य आहुति अर्हणीया इत्येषः तर्कः दिलीपेन प्रदत्तः। भवान् वैति
महान्य यत्नस्तव देवदारौ स्थातुं नियोक्तुः न हि शक्यमग्रे विनाश्य रक्षं स्वयं रक्षतेन किमपि अहिंस्यस्तव जन्मतोऽहं यतः शरीरे भव मे दयालुः एकांत विध्वंसितु मद्विधानं पिंडेषु अनास्था खलु भौतिकेषु संबंधमाभाषण पूर्वमाहुर्वृत्तः सा नौ संगतयोः वनान्ते तत् भूतनाथानुगनाहर्षित्वं सम्बन्धिनो मे प्रणयं विहन्तुं तद् भूतनाथानुगनाहर्षित्वं सम्बन्धिनो मे प्रणयं विहन्तुम्। दिलीपः शस्त्रं त्यक्त्वा स्वदेहं सिंहस्य पारणार्थं समर्पितवान्। उत्तिष्ठ वत्स उत्तिष्ठ। उत्तिष्ठ वत्सेत्यमृतायमानम् वचो निशम्यो स्थितमुत्थितः सन् ददर्श राजा जननी निवस्वां गामग्रता प्रस्रविणीं न सिंहम् ददर्श राजा जननी निवस्वां गामग्रता प्रस्रविणीं न सिंहम्। साधो साधो मायां मयोद्भाव्य परीक्षितोऽसि ऋषि प्रभावान् मयि नान्तकोऽपि प्रभु प्रहर्तुं किमुतान्य हिंस्राः भक्त्या गुरो मयि अनुकम्पया च प्रीतास्मि ते पुत्र वरं वृणीष्व न केवलानां पयसां प्रसूतिम् अवेहि मां कामदुघां प्रसन्नाम् अवेहि मां कामदुघां प्रसन्नाम्। आशीर्वादं लब्ध्वा प्रसन्नचित्तः सन्नपि दिलीपः स्वविवेकपुरस्सरः कथयति। वश्चस्य होमार्थ विधेश्च शेषं गुरुः अनुज्ञाम् अधिगम्य मातः ऊधस्यमीच्छामि तव उपभोक्तुं षष्ठांसं मुर्व्या इव रक्षितायाः षष्ठांसं मुर्व्या इव रक्षितायाः। वात्सल्येन परिपूर्णः आत्मा यस्य सः राजा दिलीपः नन्दिन्याः वत्सस्य सन्तृप्ते अनन्तरम् आहूत्या परम् अवशेषं नन्दिनी पयः प्रसादरूपेण पपौ वसिष्ठेन अनुमतौ दम्पती प्रातः काले स्वराजधानीं प्रते प्रस्थितौ। उच्छ्रित ध्वज पताके स्वे राज्ये राजा दिलीपः पुनः धर्मोचितं शासनम् आरब्धवान्। नगरजनैः जयघोषणाः कृताः। राज्ञा सुदक्षिणया इक्ष्वाकुवंशस्य कुलभूषणं गर्भं धृतम्। राज्ञा सुदक्षिणया इक्ष्वाकुवंशस्य कुलभूषणं गर्भं धृतम्। पुरन्दर श्री पुरमुत्पताकम् प्रविश्य पौरे रविनन्द्यमाना भुजे भुजंगेन्द्र समान सारे भूयः स भूमेर दुरमास संज भूयः स भूमेर दुरम आस संज अथ नयन समुत्थम ज्योतिरत्रेरिव द्यौः सुरसरिदिव तेजो वह्नि निश्च्यूतमैषम् नरपति कुलभूत्यै गर्भमाधत्त राज्ञी गुरुभिरभिनिविष्टं लोकपालानुभावैः गुरुभिरभिनिविष्टं लोकपालानुभावैः। इति रघुवंश महाकाव्ये द्वितीया सर्गा नंदिनी वरप्रदानो नाम। उमा महेश्वराभ्यां नमः। ओम। धन्यवादः। अहं कुसुम जैन कर्णावतीतः सूत्रधार। अहं सुरेश गुप्ता कालिदासस्य भूमिकायाम् अस्मिन् नाटके मूलतः उत्तरप्रदेशे निवासी वर्तमानकाले मुम्बै निकटस्थ थाने नगरे वसामि। सुप्रभा मिश्र राजा दिलीपः। अहं भगवती पंड्या
पुण्यनगरेतः अद्य अहं UK मध्ये निवसामि। अहं वन्दना पटेल भेण्णुः। नमो नमः। अहं पुष्पाबन मुम्बईतः वसिष्ठः। रघुवंशं द्वितीयसर्गस्य पाठनार्थं सर्वोधिक परिश्रमः कृतः हरीश महोदय, धन्यवाद। अहं हरीश व्यास, मूलतः वडोदर नगरतः अधुना कर्णावती नगर्यां निवसामि। अहं संस्कृतं पाठितवान्, संस्कृतस्य अध्ययनम् अध्यापनं च कृतवान्। नाट्यविषये अपि अध्यापकः आसम्। तत्कृते रघुवंश द्वितीयसर्गस्य अध्यापनानन्तरं मया चिन्तितं सर्गस्य वाचिकमपि कर्तव्यम्। सर्वैः भावयुक्तं वाचिकं कृतं। प्रसन्नोऽस्मि। भूरि भूरि अभिनन्दनानि।